सौराष्ट्रदेशे विशदेति रम्ये ज्योतिर्मयं चन्द्र कलावतंसं भक्तिप्रधानाय कृपावतीर्णं तं सोमनाथं शरणं प्रपद्ये। तं सोमनाथं शरणं प्रपद्ये। श्रीशैलशृङ्गे विबुधातिसङ्घे तुलाद्रितुङ्गेऽपि मुधा वसन्तं तमर्जुनं मल्लिकापूर्वमेकं नमामि संसार समुद्रसेतुं। नमामि संसार समुद्रसेतुम्। आवन्तिकायां विहितावतारं मुक्तिप्रधानाय च सज्जनानाम् अकालमृत्यो परिरक्षणार्थं वन्दे महाकाल महासुरेशं। वन्दे महाकाल महासुरेशं। कावेरिका नर्मदयो पवित्रे समागमे सज्जनतारणाय सदैव मां धातृपुरे वसन्त ओंकारमीशं शिवमेकमीडे। ओंकारमीशं शिवमेकमीडे। पूर्वोत्तरे प्रज्वलिकानिधाने सदा वसन्तं गिरिजासमेतं सुरासुराराधितपादपद्मं श्रीवैद्यनाथं तमहं नमामि। श्रीवैद्यनाथं तमहं नमामि। याम्ये सदङ्गे नगरेति रम्ये विभूषिताङ्गं विविधैश्च भोग्यैः सद्भक्तिमुक्ति प्रथमीशमेकं श्रीनाथनाथं शरणं प्रपद्ये। श्रीनागनाथं शरणं प्रपद्ये। महाद्रिपार्श्वे चटतटे रमन्तं सम्पूज्यमानं सततं मुनीन्द्रैः सुरासुरैर्यक्ष महोरगाढ्यैः केदारमीशं शिवमेकमीडे। केदारमीशं शिवमेकमीडे। सह्याद्रिशीर्षे विमले वसन्तं गोदावरीतीर पवित्रदेशे युद्वर्शनात् पातकमाशुनाशं प्रयाति तं त्र्यम्बकमीशमीडे। प्रयाति तं त्र्यम्बकमीशमीडे। सुताम्रपर्णी जलराशियोगे निबध्य सेतुं विशिखैरसङ्ख्ये श्रीरामचन्द्रेण समर्पितं त्वं रामेश्वराख्यं नियतं नमामि। तं रामेश्वराख्यं नियतं नमामि। यं डाकिनी शाकिनीका समाजै निषेव्यमाणं विशिताशनश्चै सदैव भीमादि पदप्रसीदतं त्वं शङ्करं भक्त हितं नमामि। तं शङ्करं भक्त हितं नमामि। सानन्दमानन्दवने वसन्त मानन्दकन्धं हतपापवृन्दं वाराणसीनाथ मनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। इलापुरे रम्य विशालकेऽस्मिन् उल्लसन्तं च जगद्वरेण्यं वन्दे महोदार तरस्वभावं कृष्णेश्वराख्यं शरणं प्रपद्ये। कृष्णेश्वराख्यं शरणं प्रपद्ये। ज्योतिर्मया द्वादश लिङ्गगानं शिवात्मनां प्रोक्तमिदं क्रमेण स्तोत्रं पठित्वा मनुज्योतिभक्त्या फलं तदालोक्यं निजं भजेच्च। फलं तदालोक्य निजं भजेच्च। नमः पार्वतीपते हर हर महादेव। नमः पार्वतीपते हर हर महादेव। नमः पार्वतीपते हर हर महादेव। सौराष्ट्रदेशे विशदेति रम्ये ज्योतिर्मयं चन्द्र कलावतंसं भक्तिप्रदानाय कृपावतीर्णं तं सोमनाथं शरणं प्रपद्ये। तं सोमनाथं शरणं प्रपद्ये। श्रीशैलशृङ्गे विभुतातिसङ्घे तुलाद्रितुङ्गेऽपि मुधा वसन्तं तमर्जुनं मल्लिकापूर्वमेकं नमामि संसार समुद्रसेतुं। नमामि संसार समुद्रसेतुम्। आवन्तिकायां विहितावतारं मुक्तिप्रधानाय च सज्जनानाम् अकालमृत्यो परिरक्षणार्थं वन्दे महाकाल महासुरेशं। वन्दे महाकाल महासुरेशं। कावेरिका नर्मदयो पवित्रे समागमे सज्जनतारणाय सदैव मां धातृपुरे वसन्त ओंकारमीशं शिवमेकमीडे। ओंकारमीशं शिवमेकमीडे। पूर्वोत्तरे प्रज्वलितानिधाने सदा वसन्तं गिरिजासमेतं सुरासुराराधितपादपद्मं श्रीवैद्यनाथं तमहं नमामि। श्रीवैद्यनाथं तमहं नमामि। याम्ये सदङ्गे नगरेति रम्ये विभूषिताङ्गं विविधैश्च भोग्यैः सद्भक्तिमुक्ति प्रथमीशमेकं श्रीनागनाथं शरणं प्रपद्ये। श्रीनागनाथं शरणं प्रपद्ये। महाद्रिपार्श्वे चटतटे रमन्तं सम्पूज्यमानं सततं मुनीन्द्रै सुरासुरैयक्ष महोरगाढ्यै केदारमीशं शिवमेकमीडे केदारमीशं शिवमेकमीडे। सह्याद्रिशीर्षे विमले वसन्तं गोदावरीतीर पवित्रदेशे युद्वर्शनात् पातकमाशुनाशं प्रयाति तं त्र्यम्बकमीशमीडे प्रयाति तं त्र्यम्बकमीशमीडे। सुताम्रपर्णी जलराशियोगे निबध्य सेतुं विशिखैरसङ्ख्ये श्रीरामचन्द्रेण समर्पितं त्वं रामेश्वराख्यं नियतं नमामि तं रामेश्वराख्यं नियतं नमामि। यं डाकिनी शाकिनीका समाजै निषेव्यमाणं विशिताशनश्चै सदैव भीमादि पदप्रसीदतं त्वं शङ्करं भक्त हितं नमामि तं शङ्करं भक्त हितं नमामि। सानन्दमानन्दवने वसन्त मानन्दकन्धं हतपापवृन्दं वाराणसीनाथ मनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये। इलापुरे रम्य विशालकेऽस्मिन् उल्लसन्तं च जगद्वरेण्यं वन्दे महोदार तरस्वभावं कृष्णेश्वराख्यं शरणं प्रपद्ये कृष्णेश्वराख्यं शरणं प्रपद्ये। ज्योतिर्मया द्वादश लिङ्गगानं शिवात्मनां प्रोक्तमिदं क्रमेण स्तोत्रं पठित्वा मनुजोतिभक्त्या फलं तदालोक्यं निजं भजेच्च फलं तदालोक्य निजं भजेच्च। नमः पार्वतीपते हर हर महादेव। नमः पार्वतीपते हर हर महादेव। नमः पार्वतीपते हर हर महादेव। सौराष्ट्रदेशे विशदेति रम्ये ज्योतिर्मयं चन्द्र कलावतंसं भक्तिप्रदानाय कृपावतीर्णं तं सोमनाथं शरणं प्रपद्ये तं सोमनाथं शरणं प्रपद्ये। श्रीशैलशृङ्गे विबुधातिसङ्घे तुलाद्रितुङ्गेऽपि मुधा वसन्तं तमर्जुनं मल्लिकापूर्वमेकं नमामि संसार समुद्रसेतुं नमामि संसार समुद्रसेतुम्। आवन्तिकायां विहितावतारं मुक्तिप्रधानाय च सज्जनानाम् अकालमृत्यो परिरक्षणार्थं वन्दे महाकाल महासुरेशम्। वन्दे महाकाल महासुरेशं। कावेरिका नर्मदयो पवित्रे समागमे सज्जनतारणाय सदैव मां धातृपुरे वसन्त ओंकारमीशं शिवमेकमीडे। ओंकारमीशं शिवमेकमीडे। पूर्वोत्तरे प्रज्वलितानिधाने सदा वसन्तं गिरिजासमेतं सुरासुराराधितपादपद्मं श्रीवैद्यनाथं तमहं नमामि। श्रीवैद्यनाथं तमहं नमामि। याम्ये सदङ्गे नगरेति रम्ये विभूषिताङ्गं विविधैश्च भोग्यैः सद्भक्तिमुक्ति प्रथमीशमेकं श्रीनाथनाथं शरणं प्रपद्ये। श्रीनागनाथं शरणं प्रपद्ये। महाद्रिपार्श्वे चटतटे रमन्तं सम्पूज्यमानं सततं मुनीन्द्रैः सुरासुरैयक्ष महोरगाढ्यै केदारमीशं शिवमेकमीडे। केदारमीशं शिवमेकमीडे। सह्याद्रिशीर्षे विमले वसन्तं गोदावरीतीर पवित्रदेशे युद्वर्शनात् पातकमाशुनाशं प्रयाति तं त्र्यम्बकमीशमीडे। प्रयाति तं त्र्यम्बकमीशमीडे। सुताम्रपर्णी जलराशियोगे निबध्य सेतुं विशिखैरसङ्ख्ये श्रीरामचन्द्रेण समर्पितं त्वं रामेश्वराख्यं नियतं नमामि। तं रामेश्वराख्यं नियतं नमामि। यं डाकिनी शाकिनीका समाजै निषेव्यमाणं विशिताशनश्चै सदैव भीमादि पदप्रसीदतं त्वं शङ्करं भक्त हितं नमामि। तं शङ्करं भक्त हितं नमामि। सानन्दमानन्दवने वसन्त मानन्दकन्धं हतपापवृन्दं वाराणसीनाथ मनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। इलापुरे रम्य विशालकेऽस्मिन् उल्लसन्तं च जगद्वरेण्यं वन्दे महोदार तरस्वभावं कृष्णेश्वराख्यं शरणं प्रपद्ये। कृष्णेश्वराख्यं शरणं प्रपद्ये। ज्योतिर्मया द्वादश लिङ्गगानं शिवात्मनां प्रोक्तमिदं क्रमेण स्तोत्रं पठित्वा मनुज्योतिभक्त्या फलं तदालोक्यं निजं भजेच्च। फलं तदालोक्य। निजं भजेच्व। नमः पार्वतीपते हर हर महादेव। नमः पार्वतीपते हर हर महादेव। नमः पार्वतीपते हर हर महादेव। सौराष्ट्रदेशे विशदेति रम्ये ज्योतिर्मयं चन्द्र कलावतंसं भक्तिप्रधानाय कृपावतीर्णं तं सोमनाथं शरणं प्रपद्ये। तं सोमनाथं शरणं प्रपद्ये। श्रीशैलशृङ्गे विबुधातिसङ्घे तुलाद्रितुङ्गेऽपि मुधा वसन्तं तमर्जुनं मल्लिकापूर्वमेकं नमामि संसार समुद्रसेतुं। नमामि संसार समुद्रसेतुम्। आवन्तिकायां विहितावतारं मुक्तिप्रधानाय च सज्जनानाम्। अकालमृत्यो परिरक्षणार्थं वन्दे महाकाल महासुरेशं। वन्दे महाकाल महासुरेशं। कावेरिका नर्मदयो पवित्रे समागमे सज्जनतारणाय सदैव मान्धातृपुरे वसन्त ओंकारमीशं शिवमेकमीडे। ओंकारमीशं शिवमेकमीडे। पूर्वोत्तरे प्रज्वलिकानिधाने सदा वसन्तं गिरिजासमेतं सुरासुराराधितपादपद्मं श्रीवैद्यनाथं तमहं नमामि। श्रीवैद्यनाथं तमहं नमामि। याम्ये सदङ्गे नगरेति रम्ये विभूषिताङ्गं विविधैश्च भोग्यैः सद्भक्तिमुक्ति प्रथमीशमेकं श्रीनागनाथं शरणं प्रपद्ये। श्रीनागनाथं शरणं प्रपद्ये। महाद्रिपार्श्वे चटतटे रमन्तं सम्पूज्यमानं सततं मुनीन्द्रैः सुरासुरैर्यक्ष महोरगाढ्यैः केदारमीशं शिवमेकमीडे। केदारमीशं शिवमेकमीडे। सह्याद्रिशीर्षे विमले वसन्तं गोदावरीतीर पवित्रदेशे युद्वर्शनात् पातकमाशुनाशं प्रयाति तं त्र्यम्बकमीशमीडे। प्रयाति तं त्र्यम्बकमीशमीडे। सुताम्रपर्णी जलराशियोगे निबध्य सेतुं विशिखैरसङ्ख्ये श्रीरामचन्द्रेण समर्पितं त्वं रामेश्वराख्यं नियतं नमामि। तं रामेश्वराख्यं नियतं नमामि। यं डाकिनी शाकिनीका समाजै निषेव्यमाणं विशिताशनश्चै सदैव भीमादि पदप्रसीदतं त्वं शङ्करं भक्त हितं नमामि तं शङ्करं भक्त हितं नमामि। सानन्दमानन्दवने वसन्त मानन्दकन्धं हतपापवृन्दं वाराणसीनाथ मनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये। इलापुरे रम्य विशालकेऽस्मिन् उल्लसन्तं च जगद्वरेण्यं वन्दे महोदार तरस्वभावं कृष्णेश्वराख्यं शरणं प्रपद्ये कृष्णेश्वराख्यं शरणं प्रपद्ये। ज्योतिर्मया द्वादश लिङ्गगानं शिवात्मनां प्रोक्तमिदं क्रमेण स्तोत्रं पठित्वा मनुज्योतिभक्त्या फलं तदालोक्यं निजं भजेच्च फलं तदालोक्य निजं भजेच्च। नमः पार्वतीपते हर हर महादेव। नमः पार्वतीपते हर हर महादेव। नमः पार्वतीपते हर हर महादेव। सौराष्ट्रदेशे विशदेति रम्ये ज्योतिर्मयं चन्द्र कलावतंसं भक्तिप्रदानाय कृपावतीर्णं तं सोमनाथं शरणं प्रपद्ये तं सोमनाथं शरणं प्रपद्ये। श्रीशैलशृङ्गे विभुतातिसङ्घे तुलाद्रितुङ्गेऽपि मुधा वसन्तं तमर्जुनं मल्लिकापूर्वमेकं नमामि संसार समुद्रसेतुं नमामि संसार समुद्रसेतुम्। आवन्तिकायां विहितावतारं मुक्तिप्रधानाय च सज्जनानाम् अकालमृत्यो परिरक्षणार्थं वन्दे महाकाल महासुरेशं वन्दे महाकाल महासुरेशं। कावेरिका नर्मदयो पवित्रे समागमे सज्जनतारणाय सदैव मां धातृपुरे वसन्त ओङ्कारमीशं शिवमेकमीडे ओङ्कारमीशं शिवमेकमीडे। पूर्वोत्तरे प्रज्वलितानिधाने सदा वसन्तं गिरिजासमेतं सुरासुराराधितपादपद्मं श्रीवैद्यनाथं तमहं नमामि श्रीवैद्यनाथं तमहं नमामि। याम्ये सदङ्गे नगरेति रम्ये विभूषिताङ्गं विविधैश्च भोग्यैः सद्भक्तिमुक्ति प्रथमीशमेकं श्रीनाथनाथं शरणं प्रपद्ये। श्रीनागनाथं शरणं प्रपद्ये। महाद्रिपार्श्वे चटतटे रमन्तं सम्पूज्यमानं सततं मुनीन्द्रैः सुरासुरैयक्ष महोरगाढ्यै केदारमीशं शिवमेकमीडे। केदारमीशं शिवमेकमीडे। सह्याद्रिशीर्षे विमले वसन्तं गोदावरीतीर पवित्रदेशे युद्वर्शनात् पातकमाशुनाशं प्रयाति तं त्र्यम्बकमीशमीडे। प्रयाति तं त्र्यम्बकमीशमीडे। सुताम्रपर्णी जलराशियोगे निबध्य सेतुं विशिखैरसङ्ख्ये श्रीरामचन्द्रेण समर्पितं त्वं रामेश्वराख्यं नियतं नमामि। तं रामेश्वराख्यं नियतं नमामि। यं डाकिनी शाकिनीका समाजै निषेव्यमाणं विशिताशनश्चै सदैव भीमादि पदप्रसीदतं त्वं शङ्करं भक्त हितं नमामि। तं शङ्करं भक्त हितं नमामि। सानन्दमानन्दवने वसन्त मानन्दकन्धं हतपापवृन्दं वाराणसीनाथ मनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। इलापुरे रम्य विशालकेऽस्मिन् उल्लसन्तं च जगद्वरेण्यं वन्दे महोदार करस्वभावं कृष्णेश्वराख्यं शरणं प्रपद्ये। कृष्णेश्वराख्यं शरणं प्रपद्ये। ज्योतिर्मया द्वादश लिङ्गगानं शिवात्मनां प्रोक्तमिदं क्रमेण स्तोत्रं पठित्वा मनुज्योतिभक्त्या फलं तदालोक्यं निजं भजेच्च। फलं तदालोक्य निजं भजेच्च। नमः पार्वतीपते हर हर महादेव। नमः पार्वतीपते हर हर महादेव। नमः पार्वतीपते हर हर महादेव। सौराष्ट्रदेशे विशदेति रम्ये ज्योतिर्मयं चन्द्र कलावतंसं भक्तिप्रधानाय कृपावतीर्णं तं सोमनाथं शरणं प्रपद्ये। तं सोमनाथं शरणं प्रपद्ये। श्रीशैलशृङ्गे विबुधातिसङ्घे तुलाद्रितुङ्गेऽपि मुधा वसन्तं तमर्जुनं मल्लिकापूर्वमेकं नमामि संसार समुद्रसेतुं। नमामि संसार समुद्रसेतुम्। आवन्तिकायां विहितावतारं मुक्तिप्रधानाय च सज्जनानाम्। अकालमृत्यो परिरक्षणार्थं वन्दे महाकाल महासुरेशम्। वन्दे महाकाल महासुरेशम्। कावेरिका नर्मदयो पवित्रे समागमे सज्जनतारणाय सदैव मान्धातृपुरे वसन्त ओङ्कारमीशं शिवमेकमीडे। ओङ्कारमीशं शिवमेकमीडे। पूर्वोत्तरे प्रज्वलिकानिधाने सदा वसन्तं गिरिजासमेतं सुरासुराराधितपादपद्मं श्रीवैद्यनाथं तमहं नमामि। श्रीवैद्यनाथं तमहं नमामि। याम्ये सदङ्गे नगरेति रम्ये विभूषिताङ्गं विविधैश्च भोग्यैः सद्भक्तिमुक्ति प्रथमीशमेकं श्रीनाथनाथं शरणं प्रपद्ये। श्रीनागनाथं शरणं प्रपद्ये। महाद्रिपार्श्वे चटतटे रमन्तं सम्पूज्यमानं सततं मुनीन्द्रैः सुरासुरैयक्ष महोरगाढ्यै केदारमीशं शिवमेकमीडे। केदारमीशं शिवमेकमीडे। सह्याद्रिशीर्षे विमले वसन्तं गोदावरीतीर पवित्रदेशे युद्वर्शनात् पातकमाशुनाशं प्रयाति तं त्र्यम्बकमीशमीडे। प्रयाति तं त्र्यम्बकमीशमीडे। सुताम्रपर्णी जलराशियोगे निबध्य सेतुं विशिखैरसङ्ख्ये श्रीरामचन्द्रेण समर्पितं त्वं रामेश्वराख्यं नियतं नमामि। तं रामेश्वराख्यं नियतं नमामि। यं डाकिनी शाकिनीका समाजै निषेव्यमाणं विशिताशनश्चै सदैव भीमादि पदप्रसीदतं त्वं शङ्करं भक्त हितं नमामि। तं शङ्करं भक्त हितं नमामि। सानन्दमानन्दवने वसन्त मानन्दकन्धं हतपापवृन्दं वाराणसीनाथ मनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। इलापुरे रम्य विशालकेऽस्मिन् उल्लसन्तं च जगद्वरेण्यं वन्दे महोदार तरस्वभावं कृष्णेश्वराख्यं शरणं प्रपद्ये। कृष्णेश्वराख्यं शरणं प्रपद्ये। ज्योतिर्मया द्वादश लिङ्गदानं शिवात्मनां प्रोक्तमिदं क्रमेण। स्तोत्रं पठित्वा मनुज्योतिभक्त्या फलं तथा लोक्यं निजं भजेच्च। फलं तदा लोक्य निजं भजेच्च। नमः पार्वतीपते हर हर महादेव। नमः पार्वतीपते हर हर महादेव। नमः पार्वतीपते हर हर महादेव। सौराष्ट्रदेशे विशदेति रम्ये ज्योतिर्मयं चन्द्र कलावतंसं भक्तिप्रधानाय कृपावतीर्णं तं सोमनाथं शरणं प्रपद्ये। तं सोमनाथं शरणं प्रपद्ये। श्रीशैलशृङ्गे विबुधातिसङ्घे तुलाद्रितुङ्गेऽपि मुधा वसन्तं तमर्जुनं मल्लिकापूर्वमेकं नमामि संसार समुद्रसेतुं। नमामि संसार समुद्रसेतुम्। आवन्तिकायां विहितावतारं मुक्तिप्रधानाय च सज्जनानाम्। अकालमृत्यो परिरक्षणार्थं वन्दे महाकाल महासुरेशं। वन्दे महाकाल महासुरेशं। कावेरिका नर्मदयोपवित्रे समागमे सज्जनतारणाय सदैव मां धातृपुरे वसन्त ओंकारमीशं शिवमेकमीडे। ओंकारमीशं शिवमेकमीडे। पूर्वोत्तरे प्रज्वलिकानिधाने सदा वसन्तं गिरिजासमेतं सुरासुराराधितपादपद्मं श्रीवैद्यनाथं तमहं नमामि। श्रीवैद्यनाथं तमहं नमामि। याम्ये सदङ्गे नगरेति रम्ये विभूषिताङ्गं विविधैश्च भोग्यैः सद्भक्तिमुक्ति प्रथमीशमेकं श्रीनाथनाथं शरणं प्रपद्ये। श्रीनागनाथं शरणं प्रपद्ये। महाद्रिपार्श्वे चटतटे रमन्तं सम्पूज्यमानं सततं मुनीन्द्रैः सुरासुरैर्यक्ष महोरगाढ्यैः केदारमीशं शिवमेकमीडे। केदारमीशं शिवमेकमीडे। सह्याद्रिशीर्षे विमले वसन्तं गोदावरीतीर पवित्रदेशे युद्वर्शनात् पातकमाशुनाशं प्रयाति तं त्र्यम्बकमीशमीडे। प्रयाति तं त्र्यम्बकमीशमीडे। सुताम्रपर्णी जलराशियोगे निबध्य सेतुं विशिखैरसङ्ख्ये श्रीरामचन्द्रेण समर्पितं त्वं रामेश्वराख्यं नियतं नमामि। तं रामेश्वराख्यं नियतं नमामि। यं डाकिनी शाकिनीका समाजै निषेव्यमाणं विशिताशनश्चै सदैव भीमादि पदप्रसीदतं त्वं शङ्करं भक्त हितं नमामि। तं शङ्करं भक्त हितं नमामि। सानन्दमानन्दवने वसन्त मानन्दकन्धं हतपापवृन्दं वाराणसीनाथ मनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। इलापुरे रम्य विशालकेऽस्मिन् उल्लसन्तं च जगद्वरेण्यं वन्दे महोदार तरस्वभावं कृष्णेश्वराख्यं शरणं प्रपद्ये। कृष्णेश्वराख्यं शरणं प्रपद्ये। ज्योतिर्मया द्वादश लिङ्गगानं शिवात्मनां प्रोक्तमिदं क्रमेण स्तोत्रं पठित्वा मनुज्योतिभक्त्या फलं तदालोक्यं निजं भजेच्च। फलं तदालोक्य निजं भजेच्च। नमः पार्वतीपते हर हर महादेव। नमः पार्वतीपते हर हर महादेव। नमः पार्वतीपते हर हर महादेव। सौराष्ट्रदेशे विशदेति रम्ये ज्योतिर्मयं चन्द्र कलावतंसं भक्तिप्रदानाय कृपावतीर्णं तं सोमनाथं शरणं प्रपद्ये। तं सोमनाथं शरणं प्रपद्ये। श्रीशैलशृङ्गे विभुतातिसङ्घे तुलाद्रितुङ्गेऽपि मुधा वसन्तं तमर्जुनं मल्लिकापूर्वमेकं नमामि संसार समुद्रसेतुं। नमामि संसार समुद्रसेतुम्। आवन्तिकायां विहितावतारं मुक्तिप्रधानाय च सज्जनानाम् अकालमृत्यो परिरक्षणार्थां वन्दे महाकाल महासुरेशं। वन्दे महाकाल महासुरेशं। कावेरिका नर्मदयो पवित्रे समागमे सज्जनतारणाय सदैव मां धातृपुरे वसन्त ओङ्कारमीशं शिवमेकमीडे। ओङ्कारमीशं शिवमेकमीडे। पूर्वोत्तरे प्रज्वलितानिधाने सदा वसन्तं गिरिजासमेतं। सुरासुराराधितपादपद्मं श्रीवैद्यनाथं तमहं नमामि। श्रीवैद्यनाथं तमहं नमामि। याम्ये सदङ्गे नगरेति रम्ये विभूषिताङ्गं विविधैश्च भोग्यैः सद्भक्तिमुक्ति प्रथमीशमेकं श्रीनाथनाथं शरणं प्रपद्ये। श्रीनागनाथं शरणं प्रपद्ये। महाद्रिपार्श्वे चटतटे रमन्तं सम्पूज्यमानं सततं मुनीन्द्रैः सुरासुरैयक्ष महोरगाढ्यैः केदारमीशं शिवमेकमीडे। केदारमीशं शिवमेकमीडे। सह्याद्रिशीर्षे विमले वसन्तं गोदावरीतीर पवित्रदेशे युद्वर्शनात् पातकमाशुनाशं प्रयाति तं त्र्यम्बकमीशमीडे। प्रयाति तं त्र्यम्बकमीशमीडे। सुताम्रपर्णी जलराशियोगे निबध्य सेतुं विशिखैरसङ्ख्ये श्रीरामचन्द्रेण समर्पितं त्वं रामेश्वराख्यं नियतं नमामि। तं रामेश्वराख्यं नियतं नमामि। यं डाकिनी शाकिनीका समाजै निषेव्यमाणं विशिताशनश्चै सदैव भीमादि पदप्रसीदतं त्वं शङ्करं भक्त हितं नमामि। तं शङ्करं भक्त हितं नमामि। सानन्दमानन्दवने वसन्त मानन्दकन्धं हतपापवृन्दं वाराणसीनाथ मनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। इलापुरे रम्य विशालकेऽस्मिन् उल्लसन्तं च जगद्वरेण्यं वन्दे महोदार तरस्वभावं कृष्णेश्वराख्यं शरणं प्रपद्ये। कृष्णेश्वराख्यं शरणं प्रपद्ये। ज्योतिर्मया द्वादश लिङ्गगानं शिवात्मनां प्रोक्तमिदं क्रमेण स्तोत्रं पठित्वा मनुज्योतिभक्त्या फलं तदालोक्यं निजं भजेच्च। फलं तदालोक्य निजं भजेच्च। नमः पार्वतीपते हर हर महादेव। नमः पार्वतीपते हर हर महादेव। नमः पार्वतीपते हर हर महादेव। सौराष्ट्रदेशे विशदेति रम्ये ज्योतिर्मयं चन्द्र कलावतंसं भक्तिप्रधानाय कृपावतीर्णं तं सोमनाथं शरणं प्रपद्ये। तं सोमनाथं शरणं प्रपद्ये। श्रीशैलशृङ्गे विबुधातिसङ्घे तुलाद्रितुङ्गेऽपि मुधा वसन्तं तमर्जुनं मल्लिकापूर्वमेकं नमामि संसार समुद्रसेतुं नमामि संसार समुद्रसेतुम्। आवन्तिकायां विहितावतारं मुक्तिप्रधानाय च सज्जनानाम् अकालमृत्यो परिरक्षणार्थं वन्दे महाकाल महासुरेशं वन्दे महाकाल महासुरेशं। कावेरिका नर्मदयो पवित्रे समागमे सज्जनतारणाय सदैव मान्धातृपुरे वसन्त ओङ्कारमीशं शिवमेकमीडे ओङ्कारमीशं शिवमेकमीडे। पूर्वोत्तरे प्रज्वलितानिधाने सदा वसन्तं गिरिजासमेतं सुरासुराराधितपादपद्मं श्रीवैद्यनाथं तमहं नमामि श्रीवैद्यनाथं तमहं नमामि। याम्ये सदङ्गे नगरेति रम्ये विभूषिताङ्गं विविधैश्च भोग्यैः सद्भक्तिमुक्ति प्रथमीशमेकं श्रीनाथनाथं शरणं प्रपद्ये श्रीनागनाथं शरणं प्रपद्ये। महाद्रिपार्श्वे चटतटे रमन्तं सम्पूज्यमानं सततं मुनीन्द्रैः सुरासुरैयक्ष महोरगाढ्यैः केदारमीशं शिवमेकमीडे केदारमीशं शिवमेकमीडे। सह्याद्रिशीर्षे विमले वसन्तं गोदावरीतीर पवित्रदेशे युद्वर्शनात् पातकमाशुनाशं प्रयाति तं त्र्यम्बकमीशमीडे प्रयाति तं त्र्यम्बकमीशमीडे। सुताम्रपर्णी जलराशियोगे निबध्य सेतुं विशिखैरसङ्ख्ये श्रीरामचन्द्रेण समर्पितं त्वं रामेश्वराख्यं नियतं नमामि तं रामेश्वराख्यं नियतं नमामि। यं डाकिनी शाकिनीका समाजै निषेव्यमाणं विशिताशनश्चै सदैव भीमादि पदप्रसीदतं त्वं शङ्करं भक्त हितं नमामि तं शङ्करं भक्त हितं नमामि। सानन्दमानन्दवने वसन्त मानन्दकन्धं हतपापवृन्दं वाराणसीनाथ मनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये। इलापुरे रम्य विशालकेऽस्मिन् उल्लसन्तं च जगद्वरेण्यं वन्दे महोदार तरस्वभावं कृष्णेश्वराख्यं शरणं प्रपद्ये। कृष्णेश्वराख्यं शरणं प्रपद्ये। ज्योतिर्मया द्वादश लिङ्गदानं शिवात्मनां प्रोक्तमिदं क्रमेण स्तोत्रं पठित्वा मनुज्योतिभक्त्या फलं तदालोक्यं निजं भजेच्च। फलं तदालोक्य निजं भजेच्च। नमः पार्वतीपते हर हर महादेव। नमः पार्वतीपते हर हर महादेव। नमः पार्वतीपते हर हर महादेव।